ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु अपत्याधिकारप्रकरणे स्मः। अपत्याधिकारप्रकरणस्यास्य 17 पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः तत्र व्यासवरुडनिषादचण्डालबिम्बानां चेति वक्तव्यम् इति वार्तिकमादाय विमर्शः कृतः। तत्र वरुडनिषादचण्डालबिम्बादयः ये शब्दाः तेषां शब्दानाम् अपि तत्र प्रकृतेः अकङ् इति आदेशः इय इति प्रत्ययोऽपि च भवति इति पठितं। क्रमशः वारुडिकः, नैषादिकः, चाण्डालिकः, बैम्बिकः इति इमानि उदाहरणानि तत्र साधितानि। ततः परम् अस्माभिः गोत्रे कुञ्जादिभ्यश्च इति सूत्रं दृष्टं। तत्र कुञ्जादिगणपठितेभ्यः शब्देभ्यः गोत्रापत्यार्थे च्फञ् इति प्रत्ययो भवति। च्फञ्यन्ताः एते यदा कुञ्जादिगणपठिताः शब्दाः सिद्धाः भवन्ति तर्हि च्फञन्तेभ्यः शब्देभ्यः तत्र स्वार्थिकः ञः इति प्रत्ययोऽपि भवति। तदर्थं पञ्चमाध्यायस्य सूत्रं व्रातच्फञोरस्त्रियाम् इति पठितम्। कौञ्जायन्यः इति एकम् उदाहरणम् अस्माभिः साधितं। ततः परं ब्राध्नायन्यः इति उदाहरणम् अस्माभिः साधितं। तत्र स्त्रीलिङ्गे च कौञ्जायनी इत्येव रूपं, कौञ्जायन्या इति रूपं न भवति इति सूत्रे उक्तः यः निषेधः अस्त्रियां तन्निषेधबलात् अस्माभिः सः अर्थः ज्ञातः। ततः परं सूत्रं पठितम् अस्माभिः नडादिभ्यः फक् इति। गोत्रापत्यार्थे एव तत्र नडादिगणपठितेभ्यः शब्देभ्यः विशेषेण विहितत्वात् फक् इति प्रत्ययो भवति। स्युर्नाम तेषु नडादिषु केचन अकारान्ताः अपि, परन्तु अदन्तत्वात् इय न भवति विशेषविधानसामर्थ्यात्। अतः नडादिभ्यः फक् इत्यस्मात् सूत्रात् तत्र फक् इत्येव प्रत्ययः भवति। नाडायनः, चारायणः इत्यादयः प्रयोगाः अस्माभिः दृष्टाः साधिताः। ततः परं अनन्तरापत्यार्थे तु नाडिः इत्येव तत्र प्रयोगः भवति इति अस्माभिः दृष्टं। नडस्य अपत्यं पुमान् नाडिः इति। नडस्य गोत्रापत्यं पुमान् तु नाडायनः इति। एवं खलु। एवं तर्हि एवं रीत्या तत्र इमानि रूपाणि अस्माभिः दृष्टानि। ततः परं सूत्रं पठितं हरितादिभ्यो ञः इति। हरितादिगणः ज्ञातः, सः गणः तत्र विदादिगणे पठितः अवान्तरगणः भवति। नाम विदादिगणस्थाः एव एते शब्दाः भवन्ति, परन्तु कार्यविशेषस्य साधनाय हरितशब्दादारभ्य आन्तं नाम गणस्य समाप्तिं यावत् तत्र हरितादिगणः अपि कश्चन एकः गणः पठ्यते इति। ततः परं तत्र सूत्रार्थः दृष्टः। एभ्यः अञन्तेभ्यः युवापत्यार्थे फक् इति प्रत्ययो भवति इत्यस्माभिः दृष्टम्।
एवं खलु। तर्हि तत्र सिद्धान्तः कश्चन दृष्टः। नाम यद्यपि तत्र गोत्रप्रकरणे नाम गोत्रापत्यार्थाधिकारे इदं सूत्रं पठितं भवति, तथापि युवापत्यार्थकः प्रत्ययः एतेन सूत्रेण कुतः इति चेत् गोत्रान्तात् गोत्रापत्यार्थो न भवति। एको गोत्रे गोत्रे एक एव प्रत्ययः इति नियमात्। अतः तत्र गोत्रप्रत्ययान्तः तत्र शब्दः सिद्ध्यति। गोत्रप्रत्ययान्तं पदं तत्र हारित अथवा हारितः इति सिद्ध्यति। तस्मात् पुनः गोत्रप्रत्ययान्तः एव एषः फक् भवितुं नार्हति। अतः आरम्भसामर्थ्यादत्र उच्यते अयं फक् युवापत्यार्थे वर्तते, न तु गोत्रप्रत्ययार्थे, न तु गोत्रत्वे विवक्षिते अथवा गोत्रस्य विवक्षायाम् एषः प्रत्ययः नास्ति। अतः हारितायनः इत्यादीनि रूपाणि अस्माभिः साधितानि। ततः अस्माभिः तत्र ग्रन्थे मूले एव पठितं दृष्टं यद् बिदाद्यन्तरगणः हरितादिः इति तत्र स्पष्टः विषयः कृतः। इदानीम् अग्रिमस्य पाठस्य अस्माकम् आरम्भः भवति। अग्रिमश्च पाठः इदानीम् अस्य प्रकरणस्य आरभ्यते। 18 पाठः। 18 अस्मिन् पाठे इदानीम् अग्रिमं सूत्रम् अस्माभिः यत् पठनीयम् अस्ति तत् एवं भवति। यञोश्च इति। तत्र सूत्रे 2 पदे स्तः। यञोः इति एकं पदं, च इति अव्ययपदम्। यञोः इति षष्ठीविभक्तेः द्विवचनान्तं भवति, च इति अव्ययपदं भवति। तत्र प्रथमस्य पदस्य विग्रहः एवं यञ्च इञ्च यञौ तयोः यञोः इतरेतरद्वन्द्वः तत्र भवति, इतरेतरयोगद्वन्द्वः। नडादिभ्यः फक् इत्यस्मात् फक् इति अनुवर्तते। तत्र गोत्रे कुञ्जादिभ्यश्च फञ् इत्यस्मात् गोत्रे तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च ये ते अधिकाराः च यथावत् अत्र आयान्ति। तत्र सूत्रार्थो विधीयते अथवा व्याख्यातारम् आदौ पश्यामः। सः किं कथयति? गोत्रे इत्यधिकृतं यञोः विशेषणम्। एवं खलु? गोत्रे इति आयाति तत्पदं यञोः इत्यस्य विशेषणं वर्तते, न तु विधेयस्य फकः। नाम विधेयः कः वर्तते अत्र? फक् इति प्रत्ययः। तस्य विधेयस्य फकः विशेषणं तु एतद् न इति। कुतः? व्याख्यानात्। तच्च व्याख्यानं कथं? तदग्रे ज्ञास्यते। एवं किल? तर्हि अग्रे कथयति तदाह गोत्रे यौ ञौ इति सूत्रार्थः द्रष्टव्यः। गोत्रे यौ ञौ खलु? नाम गोत्रार्थे विहितौ यौ ञौ प्रत्ययौ, अर्थात् ञ इति प्रत्ययः अपि च इञ इति प्रत्ययः।
तदन्तात् फक् स्यात्। एवं खलु? तदन्तात् फक् इति प्रत्ययः भवति इत्यर्थः। अत्रापि साक्षात् सः एव सिद्धान्तः यथावत् ज्ञातव्यः, यः सिद्धान्तः अस्माभिः गतसूत्रे ज्ञातः। कः सः सिद्धान्तः अस्माभिः दृष्टः इति चेत् तत्र गतसूत्रे आरम्भसामर्थ्यात् गोत्रान्तात् गोत्रार्थे एव फक् इति प्रत्ययः यः प्रसङ्गानुरोधेन प्राप्यमाणः अस्ति सः न भवति, परन्तु गोत्रान्तात् फक् इति यः प्रत्ययः आरब्धः सः आरम्भसामर्थ्यात् युवापत्यार्थे एव भवति। एवं किल? सः प्रत्ययः गोत्रार्थे न भवति इति तद्वत् अत्रापि यञोश्च इत्यत्र। यतः गोत्रार्थे तत्र यञ् इति प्रत्ययः विधीयते, गर्गादिभ्यो यञ्, इञ् इत्यपि प्रत्ययः विधीयते, अत इञ्। तर्हि तदन्तात् यः फक् यञोश्च इत्यनेन क्रियमाणः अस्ति सः फक् अत्र युवापत्यार्थे भविष्यति। युवापत्यं किं, गोत्रापत्यं च किम् इति वयं जानीमः। अतः तदेव सूत्रार्थस्तु उक्तः गोत्रे यौ यञौ तदन्तात् फक् स्यात् इति। परन्तु तदेव यथा गतसूत्रे उक्तं नाम यूनि एव अयं, तद्वत् अयमपि यूनि एव, नाम युवापत्यार्थे एव एष फक् अपि विधास्यते इत्यर्थः। समीचीनं। व्याख्याता अग्रे किं कथयति तत् पश्यामः। सामर्थ्याद्योन्ययं तत्पठितमेव अस्माभिः, नाम आरम्भसामर्थ्यात् गोत्रान्तात् गोत्रार्थे अयं प्रत्ययः न, परन्तु गोत्रान्तात् युवापत्यार्थे अयं प्रत्ययः इति समर्थव्यम्। अग्रे न हि गोत्रप्रत्ययात् गोत्रप्रत्ययोऽस्ति। एवं खलु? गोत्रप्रत्ययात् गोत्रप्रत्ययः न भवति। कुतः? एको गोत्रे इति नियमात्, नाम एको तत्र एको गोत्रे इति नियमः कृतः अस्ति, अतः कृत्वा। अग्रे अनातीति मूले पश्यन्तु। अनाति इत्युक्तेः आपत्यस्य, तत्सूत्रम् अस्माभिः पूर्वं पठितं वर्तते, आपत्यस्य च तद्धिते नाति इति, नाम अस्मिन्नेव प्रकरणे तद् अपत्याधिकारप्रकरणे एव तत्सूत्रं पठितम्। आपत्यस्य च तद्धिते नाति इति। कः तस्य अर्थः स्मर्तव्यः? हलः परस्य अपत्ययकारस्य लोपः स्यात् तद्धिते परे न त्वाकारे, परन्तु सः तद्धितप्रत्ययः आकारादिः नैव स्यात् इति अस्माभिः पूर्वं पठितमस्ति। अतः मूले किम् उच्यते अत्र प्रकृते तत् पश्यन्तु। नाम अनाति इत्युक्तेः, नाम आपत्यस्य च तद्धिते नाति इति सूत्रे अनाति इति यः निषेधः उक्तः, तस्मात् निषेधात् यलोपो न, नाम यकारस्य लोपो न भवति। क्व? गार्ग्यायणः इत्यस्मिन् प्रयोगे इत्यर्थः। एवं खलु? तर्हि गार्ग्यायणः इत्यत्र कथं तत्र आपत्यस्य च तद्धिते नाति इत्यस्य सूत्रस्य इत्यस्मिन् सूत्रे उक्तस्य निषेधस्य प्रवृत्तिः भवति। तद् गार्ग्यायणः इत्यस्य रूपस्य सिद्धिं कृत्वा ज्ञास्यते। गर्गः प्रथमः पुरुषः। गर्गस्य अपत्यं तत्र नाम गोत्रापत्यं गार्ग्यः केन विधीयते? गर्गादिभ्यो यङ् इत्यनेन विधीयते। एवं खलु? तर्हि गर्ग य इति स्थितिः भवति।
आदिवृद्धिः गार्ग य गकारोत्तरवर्ती यः अकारः सः लुप्यते गार्ग्य सु सस्य ऋत्वविसर्गे सति गार्ग्यः इति रूपं सिद्ध्यति इति अस्माभिः तत्र पूर्वमपि रूपसिद्धिः एषा कृता अस्ति। अत्रापि व्याख्याता कथयति गोत्रं गार्ग्यः नाम गोत्र प्रथमपुरुषस्य गोत्रसंज्ञकः अथवा गोत्रस्थाने नाम यः तिष्ठति गोत्रस्थाने यः तिष्ठति अथवा गोत्रस्थानीयः यः नाम तस्य प्रपौत्रः सः गार्ग्यः गर्गस्य पौत्रः गार्ग्यः गर्गादित्वाद्यङ् इति अस्माभिः स्पष्टीकृतमेव। अग्रे कथयति गार्ग्यस्य अपत्यं युवा इति एवं खलु। तत्र वस्तुतः गार्ग्यस्य अपत्यं युवा इति न खलु वक्तव्यं, गर्गस्य अपत्यं युवा इति वक्तव्यमिति मम भाति। एवं खलु। गार्ग्यस्य अपत्यं युवा इत्यपि कथयितुं शक्यते, नाम यः गार्ग्यः वर्तते तस्य चतुर्थादिनम् अपत्यं पौत्रप्रभृतिगोत्रम् इति तस्य अग्रे गत्वापि कश्चन युवापत्यार्थकः भवितुम् अर्हति, परन्तु प्रकृते प्रसङ्गः यथा वर्तते तत्र गर्गस्य अपत्यं युवा इति वक्तव्यं। कथयति इत्यर्थे, नाम अस्मिन् अर्थे तत्र ययन्तात् फकि एवं खलु। गार्ग्य इति शब्दः फगन्तः खलु, अतः ययन्तात् फकि नाम फक् प्रत्यये सति आयन्नादेशे आयन् इति आदेशः भवति। का स्थितिः जायते? गार्ग्य आयन् अनादि इति पर्युदासात् तदनन्तरं तत्र यकारात् परतः यः विद्यमानः अकारः तस्य लोपः अपि भवति खलु यस्येति चैत्यनेन, अतः गार्ग्य आयन इत्यवस्थायाम् अनादीति पर्युदासात् तत्र आपत्यस्य च तद्धितेनादि इति इत्यत्र नाम अपत्यार्थे विहितस्य तत्र प्रत्ययस्य यकारस्य लोपः भवति यदि तादृशः तद्धितसंज्ञकः प्रत्ययः परतः भवति यस्य आदौ अथवा आदिवर्णः आ इति न भवति, अपि तु आ भिन्नः वर्णः यदा परतः भवति। अत्र तु तथा नास्ति, अत्र तु आ इति वर्णः तद्धितप्रत्ययस्य आद्यः वर्णः लब्धः वर्तते। कः सः? आयन्। आयन् इत्यत्र विद्यमानः आ इति। अतः गार्ग्यायन यकारः तथैव तिष्ठति, तस्य लोपो न भवति। अतः गार्ग्यायन अट्कुवाङ्नुम् इत्यादिना अणत्वं, गार्ग्यायण सुप्रत्ययः सस्य ऋत्वविसर्गे सति गार्ग्यायणः इति प्रयोगः सिद्ध्यति। एवं खलु। साक्षादेवमेव दाक्षायणः इति ययन्तस्य उदाहरणं दृष्टम्, इदानीम् इयन्तस्य उदाहरणं द्रष्टव्यं वर्तते। दक्षस्य गोत्रापत्यं दाक्षिः एवं खलु। अत अदन्तात् इयप्रत्ययः तत्र भवति। अतः दाक्षिः इति सिद्ध्यति। दाक्षि इति इकारान्तात् प्रातिपदिकात्। अग्रे कथयति व्याख्याता दाक्षेः अपत्यं युवा इत्यस्मिन् अर्थे दाक्षायणः इति प्रयोगो भवति। दाक्षी इत्यस्मात् फक् एवं खलु। केन? ञञोश्च आयन्नादेशः इकारलोपः एवं खलु। दाक्षायणः इत्येव खलु प्रयोगः साधनीयः। का स्थितिः? दाक्षी आयन् सत्यं तत् आगतं खलु। इकारस्य यदा लोपः जातः भत्वात् दाक्ष आयन दाक्षायन सु सस्य ऋत्वविसर्गे सति
एवञ्च यञन्तात् गोत्रापत्यस्य फकः उदाहरणं दृष्टं गार्ग्यायणः, इयन्तात् गोत्रापत्यस्य फकः उदाहरणं दृष्टं दाक्षायणः। एवं खलु सूत्रे मूले एतावान् विचारः कृतः वर्तते। तत्र व्याख्याता अग्रे किमपि पृच्छति। किं पृच्छति? गोत्रे किम् इति उक्तं खलु। यञ्योश्च इत्यत्र उक्तं खलु गोत्रे यौ यञौ इति। गोत्रार्थे विहिताभ्यां तत्र गोत्रार्थे विहितात् ञयन्तात् इयन्ताच्च फक्। गोत्रार्थे तु यदि एषः यञ् अथवा इय न विहितः तर्हि न, तर्हि फक् न। तर्हि तत् कीदृशं किं स्थलं तद्विषये अग्रे कथयति। किं कथयति तत् पश्यन्तु। सुतङ्गमस्य अदूरभवः। कः अर्थः अत्र? अदूरभवः। गोत्रार्थो नास्ति। अयञ्च अर्थः अग्रे पठिष्यते, चातुरर्थिकप्रकरणे पठिष्यते। सुतङ्गमस्य अदूरभवः एवं खलु इत्यर्थे। सुतङ्गमस्य अदूरभवः इत्यस्मिन् अर्थे कथयति। सुतङ्गमादिभ्य इञ इत्यनेन इञ इति प्रत्ययः विधीयते। कथयति इति इञ सौतङ्गमेः अपत्येन फक् एवं खलु। नाम सौतङ्गमिः इति प्रयोगः निर्मीयते। सौतङ्गमिः इत्यस्य अत्र कः अर्थः? सुतङ्गमस्य अदूरभवः, नाम सुतङ्गमात् बहु दूरे नास्ति यः इति। एतादृशे अर्थे सुतङ्गमशब्दात् इञ प्रत्यये सति सौतङ्गमिः इति रूपं सिद्ध्यति। इदानीम् इदमपि इयन्तम् एव खलु। सत्यम् इयन्तं, परन्तु गोत्रार्थे विहितः यः इञ तदन्तं न इदम्। इदं तु अदूरभवार्थे विहितः इञ। अदूरभवार्थे एष इञ विहितः अस्ति इति कृत्वा अस्मात् इयन्तात् गोत्रापत्यार्थे फक् क्षन्तव्यः, युवापत्यार्थे फक् भवितुं नार्हति। प्रकृते सौतङ्गमिः इत्येव तिष्ठति। सौतङ्गमायनः इत्यादीनि अनिष्टानि रूपाणि यानि भवन्ति तानि न लभ्यन्ते इति उच्यते। एवं खलु। ततः अग्रे कथ्यते। एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अस्माभिः अग्रिमं सूत्रं प्रति गन्तव्यं वर्तते। अग्रिमं सूत्रं वर्तते शरद्वच्छुनकदर्भाद् भृगुवत्साग्रायणेषु इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। शरद्वच्छुनकदर्भात् इति पञ्चमी विभक्तेः एकवचनं भवति। एवं किल? भृगुवत्साग्रायणेषु इति सप्तमी विभक्तेः एकवचनम् अस्ति। तत्र फक् नडादिभ्यः फक् इत्यस्मात् फक्, तत्र गोत्रे कुञ्जादिभ्यश्च फञ् इत्यस्मात् गोत्रे तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वमपि अत्र अनुवर्तते। तत्र शरद्वच्छुनकदर्भात् इत्यस्मिन् पदे अथवा अस्य पदस्य कथं विग्रहः तत् पश्यामः। शरद्वत् च शुनकश्च दर्भश्च शरद्वच्छुनकदर्भं समाहारद्वन्द्वः अत्र वर्तते। तस्मात् शरद्वच्छुनकदर्भात् इत्येवं रीत्या अत्र पञ्चमी विभक्तिः उपयुज्यते। एवं खलु। ततः अनुवृत्त्यादिकम् अस्माभिः दृष्टमेव। इदानीं व्याख्यातारम् अनुसरामः तथा मूलं पश्यामः।
कथयति व्याख्याता शेषपूरणेन सूत्रं व्याचष्टे खलु नाम शेषस्य पूरणेन एव अर्थात् यावदपेक्षितं तावदेव पूरयित्वा सूत्रस्य व्याख्यानं करोति इत्यर्थः एवं खलु कथयति गोत्रे फगिति एवं खलु नाम गोत्रे गोत्रापत्यार्थे गम्यमाने फक् इति प्रत्ययः भवति इति परन्तु विस्तरेण सूत्रार्थः अस्माभिः ज्ञातव्यः वर्तते अत्र तु लाघवेन एव सूत्रार्थः उक्तः वर्तते सूत्रार्थः एवं ज्ञातव्यः शर्द्वत् शुनक् दर्भ इति एतेभ्यः प्रातिपदिकेभ्यः कीदृशेभ्यः प्रातिपदिकेभ्यः षष्ठीसमर्थेभ्यः प्रातिपदिकेभ्यः कुतः यतः तस्यापत्यम् इत्यपि अनुवर्तते इति एतेभ्यः प्रातिपदिकेभ्यः गोत्रापत्ये फक् भवति केभ्यः प्रातिपदिकेभ्यः शरत्वत् इत्यस्मात् शुनक इत्यस्मात् दर्भ इत्यस्मात् च गोत्रापत्यार्थे गम्यमाने फक् इति प्रत्ययः भवति तत्र यथासङ्ख्यम् इदानीं द्वितीयं यत् पदमस्ति तेन सह अपि सम्बन्धः योजनीयः खलु तत्र यथासङ्ख्यं भृगु वत्स आग्रायण इत्येतेषु अपत्यविशिष्टेषु अर्थेषु एवं खलु नाम एते ये अपत्यविशिष्टार्थाः ये उक्ताः येषु अर्थेषु गम्यमानेषु एव इत्यर्थः एवं खलु नाम तदेव पुनः वदामि शरद्वत् शुनक् दर्भ इत्येतेभ्यः प्रातिपदिकेभ्यः क्रमशः भृगु वत्स आग्रायण इति एतादृशेषु अपत्यर्थेषु वाच्येषु तद्धितसंज्ञकः फक् इति प्रत्ययो भवति इत्यर्थः नाम एते तत्तद् वंश्याः अत्र परिगणिताः भृगुवंशः कश्चन वर्तते आग्रायण वत्सवंशः कश्चन वर्तते आग्रायणवंशः कश्चन वर्तते नाम तेषाम् एव तत्र नाम भृगुवत्स आग्रायण इत्येते ये वर्तन्ते एतेषु अपत्यविशिष्टेष्वर्थेषु गम्यमाने एव अत्र शरद्वत् शुनक दर्भ इत्येतेभ्यः प्रातिपदिकेभ्यः फक् इति प्रत्ययः गोत्रापत्यार्थे भविष्यति इति समीचीनम् इति सूत्रार्थः व्याख्याता किं कथयति पश्यामः गोत्रे फगिति आद्यौ बिदादी इति अस्तु द्रक्ष्यामः अग्रे मूले आद्यौ बिदादी इत्यस्मात् पूर्वं किमपि अन्यदपि उच्यमानमस्ति अञोरपवादः इति नाम ऐ इञ इत्यनयोः अयम् अपवादः वर्तते कः शरद्वच्छुनकदर्भात् भृगवत्साग्रायणेषु इति यत् सूत्रं वर्तते तद् अपवादसूत्रं वर्तते नाम अञोरपवादः कः एषः फक् इति प्रत्ययः यः च केन विधीयते शरद्वच्छुनकदर्भात् भृगवत्साग्रायणेषु इत्यनेन विधीयते समीचीनं ततः अग्रे कथयति उदाहरणे प्रविशति नाम किं ततः पूर्वं किम् उक्तवान् आद्यौ बिदादी इति आद्यौ नाम आद्यौ द्वौ यौ स्तः सूत्रे पठितौ कौ शरद्वत् इति शुनक इति च एतत् शब्दद्वयं बिदादिगणे गणपठितं नाम बिदादिगणे अपि पठितं वर्तते इति कथयति अग्रे व्याख्यातारं पश्यन्तु शरद्वच्छुनकशब्दौ बिदादी इत्यर्थः नाम एतद् शब्दद्वयं बिदादिगणे अपि पठितं वर्तते इत्यर्थः अतस्तदुभयविषये अयपवादः इत्यर्थः एवं खलु अतः नाम बिदादिगणे पठिताः ये शब्दाः तेभ्यः ऐ विहितः खलु अनृष्यानन्तर्ये बिदादिभ्यो ञ इति खलु सूत्रम् अतः तद्गणे पठिताभ्यां ताभ्यां शब्दाभ्याम् अपि ऐ इति प्रत्ययः प्राप्तः
परन्तु तस्य बाधः अत्र क्रियते, एवं खलु। तर्हि तस्मिन् गणे कुतः अनयोः शरद्वत् अपि च शुनक इत्यनयोः पाठः कृतः इति चेत् भृगुवत्सार्थभिन्नार्थे गम्यमाने तु अयि एव विवक्षितः, परन्तु भृगुवत्सापत्यविशिष्टार्थः यदि गम्यमानः तर्हि तु अयं प्रबाध्य फगेव इति कृत्वा तत्रत्यं शब्दद्वयम् अत्र विशेषेण पठितम् इत्यर्थः, एवं खलु। अग्रे कथयति, तद् पुनः पश्यन्तु तां पङ्क्तिं। शरद्वच्छुनकशब्दौ बिदादि अतस्तदुभयविषये अयपवादः इत्यर्थः स्पष्टम्। अग्रे गच्छामः। दर्भविषये तु ञोपवादः इति स्पष्टमेव। तृतीयः शब्दः दर्भ इति शब्दः पठितः, स चायन् शब्दः अकारान्तः, अतः अकारान्तात् अस्मात् शब्दात् अत इञ इत्यनेन इञ इति प्रत्ययः गोत्रार्थे प्राप्तो भवति, परन्तु सोऽपि अत्र नापेक्षितः। तमियम् अपि प्रबाध्य, नाम तम् इञ इति प्रत्ययम् अपि प्रबाध्य अत्र फक् इति प्रत्ययः एव गोत्रापत्यार्थे भवति इति अर्थः। समीचीनम्। अतः मूले यदुक्तं किम्, अञ्योरपवादः, तस्य एवं रीत्या व्यवस्था ज्ञातव्या। अस्तु, अग्रे इदानीम् उदाहरणानि द्रष्टव्यानि। प्रथम उदाहरणद्वयविषये व्याख्यात्रा न किमप्युच्यते। दर्भः कश्चित् ऋषिः, तृतीयस्य शब्दस्य एव तत्र चर्चा अस्ति क्रियमाणा। प्रथमशब्दद्वयस्य तु मूले अपि चर्चा कृता वर्तते, नाम प्रथम उदाहरणद्वयस्य अथवा सूत्रे पठितं प्रथमशब्दद्वयं तस्य उदाहरणस्य इत्यर्थः। प्रयोगः कः साधनीयः? शारद्वतायनः इति प्रयोगः साधनीयः। शारद्वतायनः प्रथमः शब्दः सूत्रे कः वर्तते? शरद्वत् इति, एवं खलु। शरद्वत् इति शब्दः वर्तते। शरद्वतः गोत्रापत्यं पुमान् इत्यस्मिन् अर्थे शरद्वच्छुनकदर्भः भृगवत्सा ग्रायणेषु इत्यनेन सूत्रेण तत्र फक् इति प्रत्ययः भवति। अतः अत्र शरद्वत् आयन, शरद्वत् आयन इति रूपं लब्धं भवति। समीचीनम्। इदानीम् अत्र भसंज्ञा वर्तते। कस्य? शरद्वत् इत्यस्य। कुतः? अजादिप्रत्ययः परतः वर्तते, यचिभम्। यचिभम् इत्यनेन पदसंज्ञायाः बाधः क्रियते इति कृत्वा शरद्वत् इत्यस्मात् यः ङस् उत्पन्नः आसीत् तस्य प्रत्ययलक्षणत्वे सत्यपि शरद्वत् इत्यस्य पदान्तत्वं कर्तुं न शक्यते। कुतः? यतोहि पदत्वस्य भत्वेन बाधो भवति। पदत्वं कृतं चेदपि तस्य बाधः जायते। पदत्वं नास्ति यदि, तर्हि पदान्ते विद्यमानं जष्ट्वकार्यमपि न प्रवर्तते। तकारस्य दकारोऽपि न भवति शरद्वत् इत्यस्य। सः शरद्वत् इति तथैव तिष्ठति। अतः शरद्वत् आयन इति उभयमपि मेलनेन शरद्वतायन इति प्रयोगो भवति। शरद्वतायन सुप्रत्ययः सस्यऋत्विसर्गे सति आदिवृद्धिरपि भवति। शरद् इत्यत्र विद्यमानः यः शकारोत्तरवर्ती अकारः, तस्य स्थाने आकारः आयाति। अतः शारद्वातायनः, एवं खलु। एवं रीत्या रूपं सिद्धं भवति। शारद्वातायनः क्षन्तव्यः, शारद्वतायनः इति। अतः शरद्वत् इति खलु शब्दः, शारद्वतायनः इति प्रयोगः सिद्ध्यति। तर्हि तत्र कथयति मूले शारद्वतायनः कः इति चेत् शरद्वतः गोत्रापत्यं पुमान् इति कथयति।
शारद्वतायनः भार्गवश्चेत् शारद्वतोऽन्यः शारद्वतस्तु अन्यः इति कथयति। एवं खलु। नाम शरद्वान् यः वर्तते तस्य पौत्रादिः वंशजः यः वर्तते सः भवति शारद्वतायनः इति। शारद्वतः तु अन्यः कश्चन भवति। एवं खलु। तत्र भृगु इति अर्थे उक्तं खलु। तर्हि भार्गवः कश्चन ऋषिः आसीत्। यदि भार्गवार्थः अत्र गम्यमानः न स्यात्, नाम भार्गववंशविषये अत्र चिन्तनं न क्रियमाणं भवेत्, नाम सः अर्थः अत्र यदि नोक्तः स्यात् तर्हि अनृष्यानन्तर्य विदादिभ्यो इत्यनेन ऐ प्रत्ययः एव भवति। अतः आदिवृद्ध्यादिकं कृत्वा शारद्वत इति अर्थः सिद्धः भवति इति तत्र उच्यते। एवं खलु। तर्हि भृग्वर्थे गम्यमाने एव तत्र शरद्वत् शब्दात् फक् प्रत्ययः। भृग्वर्थः यदि नास्ति तर्हि तु फक् प्रत्ययः न, परन्तु अनृष्यानन्तर्ये विदादिभ्यो इत्यनेन सूत्रेण ऐ प्रत्ययः एव भवति। शारद्वतः इति रूपं तत्र सिद्धं भवति इत्यर्थः। तमेव आशयं मनसि कृत्य अत्र मूले उक्तवान्। किमुक्तवान् तत् पश्यन्तु। शारद्वतायनो भार्गवः चेत् शारद्वतोऽन्यः। भृगोः गोत्रापत्यं शारद्वतायनः भवति। एवं खलु। भृगोः गोत्रापत्यं यदि न, गोत्रापत्यं भार्गवः इत्यर्थः, यदि न तर्हि सः तु भिन्नः कश्चन भवति, शारद्वतः सः उच्यते इति अयमेव भेदः तत्र अस्माभिः बुद्धौ स्पष्टीकर्तव्यः। एवं किल। इदानीम् अग्रिमं शब्दं पश्यन्तु सूत्रे। अग्रिमः शब्दः वर्तते शुनकः। तत्र कथयति शौनकायनो वास्त्यश्चेत्। एवं खलु। वत्सस्यैव अपत्यार्थे गम्यमाने, वत्सस्यैव गोत्रापत्यार्थे गम्यमाने फक्, नान्यथा। अतः वत्सस्य गोत्रापत्यं वात्स्यः इत्यपि भवति, शौनकायनः इत्यपि भवति। एवं खलु। तर्हि शुनकशब्दात् फक् प्रत्ययः अत्र भवति। किति च इत्यनेन आदिवृद्धिः। आयनादेशः शौनक आयन, ककारोत्तरवर्ती अकारः लुप्यते, शौनकायन इति। सुप्रत्ययः सस्यऋत्विसर्गस्य शौनकायनो वात्स्यः चेत्, नाम शौनकायनः इति रूपं सिद्ध्यति। यत्र तु वात्स्यार्थः नास्ति तत्र तु शुनकशब्दात् शुनकशब्दस्य विदादिगणे पाठसामर्थ्यात् अपि ऐ इति प्रत्ययः एव भवति। अतः शौनकः अन्यः, शौनकः इति रूपं तत्र सिद्ध्यति। एवं खलु। तेन किं ज्ञायते नाम तत्र वत्सस्य गोत्रापत्यभिन्नः अपि कश्चन शौनकः वर्तते। अत्र फक् प्रत्ययः वत्सस्य गोत्रापत्यार्थे विवक्षिते एव, नान्यथा इति अत्र स्पष्टता कर्तव्या। वत्सस्य गोत्रापत्यभिन्नविवक्षायां तु विदादिगणपठितत्वात् ऐ प्रत्ययः शौनकः इति रूपं सिद्ध्यति आदिवृद्ध्याद्विधानात् इत्यर्थः। समीचीनम्। इदानीं तृतीयम् उदाहरणं प्रति आगच्छामः। उदाहरणं साधनीयं वर्तते दार्भायणः। तत्र एषः कथयति। कः? अस्माकं टीकाकारः। पश्यन्तु व्याख्यायां दर्भः कश्चित् ऋषिः, कश्चन ऋषिः, तस्य नाम दर्भ इति। कथयति ऋष्यणं बाधित्वा बाह्वादित्वात् इञ। दर्भविषये अणः अपवादः भवति। एवं खलु। अयः अपवादः कथं भवति तद्दृष्टम्, इञः अपवादः च कथं भवति तदपि दृष्टं। परन्तु तत्र अञोः इत्युक्तं खलु पूर्वम्। अत्र तु ऋष्यणम् इत्युच्यते, नाम अणं प्रबाध्य इति।
मानवः अणं प्रबाध्य चेत् प्रवृत्तिः तर्हि तु तत्र अण केन वक्तव्यः इत्यस्ति वस्तुतः तत्र ऋषीयं प्रबाध्य एवं वक्तव्यं वस्तुतः इति नात्र ऋषिणं बाधित्वा बाधादित्वात् इञ इति उक्तवान् खलु सम्यक् सम्यक् अस्ति सत्यं ऋष्यणं बाधित्वा अत्र बाह्वादित्वात् इञ इति प्रवर्तते बाह्वादिगणे अपि एषः शब्दः पठितः वर्तते कः शब्दः दर्भशब्दः अतः आदौ अत्र ऋष्यन्धकवृष्णिकुरुभ्यश्च इति सूत्रमग्रे पठिष्यते तेन ऋषिवाचकेभ्यः शब्देभ्यः अण् इति प्रत्ययो विहितः भवति एवं खलु सः च अण् यः तमपि प्रबाध्य बाह्वादिगणविहितत्वात् इञ अत्र प्रवर्तते परन्तु गोत्रापत्यार्थे अत्र इञ अपि नापेक्षितः तम् इयम् अपि प्रबाध्य एषः फक् प्रवर्तते अतः एवं रीत्या अस्याः व्याख्यातुः पङ्क्तेः समन्वयनं कर्तव्यं नाम ऋष्यणं तत्र ऋष्यन्तकवृष्णुगुरुभ्यश्च इत्यनेन आदौ अण् प्राप्तः भवति तम् अणं प्रबाध्य अपि बाह्वादिभ्यश्च इत्यनेन इञ इति प्रत्ययः प्राप्तः भवति एतम् इयमपि प्रबाध्य गोत्रापत्यार्थे फगेव भवति एवं रीत्या परस्परं तत्र बाध्यबाधकभावः अवगन्तव्यः खलु अतः दर्भशब्दात् तत्र इयं प्रबाध्य दर्भशब्दात् तत्र आग्रायणार्थे गम्यमाने तृतीयः अर्थः कः उक्तः आग्रायणेषु इत्युक्तं खलु आग्रायणार्थे गम्यमाने एव तत्र दर्भशब्दात् कः प्रत्ययः फक् प्रत्ययः अतः दर्भ फक् आयनादेशः दर्भ आयन आदिवृद्धि दार्भायन इति प्रयोगः सिद्ध्यति णत्वं भवति अट्कुपाङ्गनम् इत्यनेन दार्भायणः इति प्रयोगः सिद्ध्यति अतः उच्यते तत्र मूले दार्भायणः आग्रायणश्चेत् दार्भिरन्यः दार्भायणः यदि आग्रायणः इत्युच्यते तर्हि दार्भिस्तु अन्यः नाम भिन्नः भवति इत्यर्थः एवं खलु नाम दर्भस्य गोत्रापत्यम् आग्रायणः यदि विवक्षितः तर्हि दार्भायणः इति प्रयोगः आग्रायणभिन्नः यदि विवक्षितः तर्हि दार्भिः अदन्तात् इञप्रत्ययः एव भविष्यति इत्यर्थः आग्रायणविषये किञ्चित् चर्चां कुर्वन्नस्ति व्याख्याता पश्यन्तु अग्रः नाम कश्चित् ऋषिः कश्चन ऋषिः अभूत् तस्य नाम अग्रः इति नडादिफगन्तोऽयं नाम आग्रायणः शब्दः अग्रशब्दः नडादिगणपठितः अतः तस्मात् फक् प्रत्यये सति आग्रायणः इति प्रयोगः सिद्ध्यति यद्यपि प्रकृतसूत्रे आग्रायण इति प्रयोगः साधनीयः इति न नाम ये अर्थाः उक्ताः तत्र भृगुवत्साग्रायणेषु तत्र भृगुवत्स आग्रायण इत्यादयः प्रयोगाः साधनीयाः इति न प्रयोगाः तु शारद्वतायनः अपि च शौनकायनः दार्भायणः एते एव प्रयोगाः साधनीयाः परन्तु येषु अर्थेषु गम्यमानेषु केषु भार्गवार्थे वात्सायनार्थे अपि च वत्सार्थे अपि च आग्रायणार्थे च एते प्रयोगाः क्रमशः साधनीयाः सन्ति इति अर्थः इति एतावान् विशेषः अस्मिन् सूत्रे शरद्वच्छुनकदर्भात् भृगुवत्साग्रायणेषु इत्यस्मिन् सूत्रे अस्माभिः द्रष्टुं शक्यते ततः वयम् इदानीम् अग्रिमं सूत्रं प्रवेक्ष्यामः अग्रिमं सूत्रं भवति द्रोणपर्वतजीवन्तादन्यतरस्याम् इति तत्र कथयति पदच्छेदादिकमादौ द्रष्टव्यं द्रोणपर्वतजीवन्तात् इति
एकं पदं पञ्चमीविभक्तेः एकवचनान्तम्। अन्यतरस्याम् इति पदं सप्तमीविभक्तेः एकवचनान्तं भवति। तत्र द्रोणश्च पर्वतश्च जीवन्तश्च द्रोणपर्वतजीवन्तम् एवं रीत्या समाहारद्वन्द्वः विधीयते। अस्मात् एतत् समाहारद्वन्द्वे द्रोणपर्वतजीवन्तम् इति यत् पदं वर्तते तस्य पञ्चमीविभक्तेः एकवचनं द्रोणपर्वतजीवन्तात्। यथा गतसूत्रे शरद्वच्छुनकदर्भात् इति समाहारद्वन्द्वे एकवचनान्तमासीत् तद्वत् इदमपि शब्दत्रयमत्र पठितं तदपि अस्माभिः ज्ञातं द्रोणपर्वतजीवन्त इति। अग्रे उच्यते अन्यतरस्याम् इति। अन्यतरस्यामिति विभाषाकथनाय प्रयुज्यमानं सप्तमी विभक्त्यन्तम् अव्ययम् इत्यपि वयं जानीमः। एवं खलु अत्र तदेव फक् इति अनुवर्तते। गोत्रे तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वमपि अनुवर्तते। तत्र किं कथयति व्याख्याता तत् पश्यामः। कथयति द्रोणपर्वत अग्रे कथयति अनादिरिति। मूले द्रष्टव्यं। मूले तु अन्येपि विचाराः पूर्वमुक्ताः सन्ति, तान् आदौ पश्यामः। आदौ तु सूत्रार्थः उक्तः। किम् उक्तम्? एभ्यः गोत्रे फग्वा नाम द्रोणशब्दात् पर्वतशब्दात् जीवन्तशब्दात् एतेभ्यः शब्देभ्यः विकल्पेन फक् इति प्रत्ययो भवति। नाम पक्षे अन्यः प्रत्ययः यथा यथं प्राप्तः भवति सोऽपि भवति इत्यर्थः। कस्मिन् अर्थे? गोत्रार्थे इत्यपि स्मर्तव्यं। नाम गोत्रापत्यार्थे गम्यमाने इत्यपि स्मर्तव्यम्। एवं किल? अतः तत्र प्रयोगः साध्यते। द्रोणायणः द्रोणिः नाम द्रोणस्य गोत्रापत्यं भवान् इत्यस्मिन् अर्थे द्रोणङस् इत्यस्मात् फक् प्रत्ययः फक् यत्र भवति तस्मिन् पक्षे आदिवृद्धिरपि भवति। द्रोण आयन भत्वात् अकारलोपः द्रोणायनः इति प्रयोगः सिद्धः भवति। पक्षे तु तत्र द्रोणशब्दस्य अदन्तत्वात् इञ् इति प्रत्ययः अत इञ् इत्यनेन भवति। द्रौणिः इति प्रयोगः सिद्धः भवति। द्वितीयः कः शब्दः पठितः सूत्रे इति चेत् पर्वत। पर्वत इति शब्दादपि तत्र फक् प्रत्ययः विकल्पेन गोत्रापत्यार्थे। तर्हि यस्मिन् पक्षे फक् इति प्रत्ययो भवति तत्र फकः आयनादेशे सति पर्वत आयन भत्वात् अकारलोपे आदिवृद्धौ च पार्वतायनः इति रूपं सिद्ध्यति। पक्षे तावत् गोत्रापत्यार्थे सामान्येन विहितः इञ प्रत्ययः अपि भवति। अदन्तात् विहितः यः प्रत्ययः आदिवृद्धिः भवति पार्वतिः इत्यपि प्रयोगः सिद्ध्यति खलु। तृतीयः शब्दः जीवन्त इति शब्दः वर्तते। एवं खलु। जीवन्त इति शब्दस्य अर्थः यदि ज्ञातव्यः तर्हि सकृत् कोशः द्रष्टव्यः। जीवयति जीव्यते अनेन। जीव इति धातोः रुहिनन्दी जीवी प्रणिभ्यः शिदाशिषि एतेन झच् इति प्रत्ययः विधीयते। औषधविशेषः इति वर्तते। कस्यचित् जनविशेषस्य नामापि इदं भवितुम् अर्हति। भवतु औषधविशेषार्थे अपि परिगण्यते। परन्तु अत्र अपत्यार्थः विवक्षितश्चेत् तर्हि कस्यचित् नाम आसीत् इत्यपि अस्माभिः स्मर्तव्यम्। एवं खलु। तर्हि
जीवन्तस्य गोत्रापत्यं पुमान् इत्यस्मिन् अर्थे फक् प्रत्ययः केन द्रोणपर्वतजीवन्तादन्यतरस्याम् अतः आदिवृद्धिः भकः आयनादेशः भत्वात् अकारलोपः जैवन्त् आयन जैवन्तायन सुप्रत्ययः सस्य वृत्तिविसर्गे सति जैवन्तायनः इति प्रयोगः सिद्ध्यति। पक्षे विकल्पेन खलु अयं फक् पक्षे इयम् अपि भवति अतः जैवन्तिः इत्यपि प्रयोगः सिद्धः भवति इत्यर्थः। समीचीनम्। अग्रे कथयति व्याख्याता द्रोणशब्दविषये तत्र मूलेपि उच्यमानं वर्तते। व्याख्याता मूले द्रोणशब्दविषये यद् उच्चारणं कृतं तद्विषये आरम्भं कुर्वन्नस्ति। किं कथयति पश्यन्तु। अश्वत्थाम्नः पिता यः महाभारते कलेः आदौ प्रसिद्धः, एवं खलु महाभारतकालः तत्र गतयुगस्य अन्तिमकालः, तस्य आदौ द्रोणः सञ्जातः इति महाभारतादौ यदुच्यते तत्र अश्वत्थाम्नः पिता आसीत् खलु कः? द्रोणः। पाण्डुपुत्राणां दुर्योधनादीनां कौरवाणां च गुरुः यः आसीत् सः महाभारते प्रसिद्धः। तदपेक्षया अग्रे कथयति तदपेक्षया अन्य एव अयम् अनादिर्द्रोण इत्यर्थः। नाम तस्य अपेक्षया अयं तु अन्यः एव वर्तते कश्चन अनादिः। कः? द्रोणः, यः अत्र उच्यमानः वर्तते इति। तदेव मूले उक्तं किम्? अनादिः इह द्रोणः। नाम यस्य आदिः नास्ति। आदिः कस्य न भवति? आदिः तु ईश्वरस्य न भवति, अन्तमपि न भवति। अतः सः वा अत्र द्रोणशब्देन विवक्षितः स्याद्वा एतदर्थम् एकवारं वैदिकवाङ्मयस्य तत्र शब्दकोशोऽपि द्रष्टव्यः। अथवा द्रोण आकृतिः तत्र परिमाणविशेषाय उपयुज्यमानः पात्रविशेषः यः द्रोण इति शब्देन उच्यते तद्विषये वा अत्र कथितं स्यात्। तद्विषये यदि कथितं तर्हि अनादित्वं तस्य कथम् इत्यपि द्रष्टव्यम्। अतः अत्र सूत्रे नाम अभिप्रायः कः? अत्र सूत्रे अनादिः एव द्रोणः गृहीतः। सादिः यः अश्वत्थाम्नः पुत्रः वर्तते द्रोणः, कलेः आदौ यः सञ्जातः स तु न अत्र विवक्षितः इति उच्यते। अग्रे किमुच्यते? अश्वत्थाम्नीति अग्रे मूले कथयन्नस्ति। अश्वत्थाम्नि अनन्तरे, नाम अनन्तरे अश्वत्थाम्नि तूपचारात् इत्युच्यते। नाम अश्वत्थाम्नः अर्थे नाम अश्वत्थामा यः वर्तते अनन्तरापत्यरूपः। कस्य अनन्तरापत्यत्वेन परिगणनम्? अश्वत्थाम्नः द्रोणस्य अन्तरापत्यत्वेन परिगणनम्, अथवा तत्र ऐतिह्यं वर्तते द्रोणस्य अनन्तरापत्यं कः? अश्वत्थामा। अतः तादृशे अनन्तरे अश्वत्थाम्नि तु उपचारात्, नाम तादृश अश्वत्थाम्नि विषये तु द्रोणी इति शब्दः यः अत्र उपयुज्यमानः वर्तते सः तु उपचारात् यदि उपयुज्यते क्वापि सः तु उपचारात् प्रयुज्यते इत्यर्थः। उपचारो नाम तद् कथयन्नस्ति अग्रे। नाम द्रोणाचार्यस्य मूले व्याख्यानं पश्यन्तु। द्रोणाचार्यस्य अनन्तरापत्ये अश्वत्थाम्ने द्रोणायन इति प्रयोगः इत्यर्थः। द्रोणायन इति द्रोणायन अश्वत्थाम्ने द्रोणायनः इति प्रयोगः क्रियते इत्यर्थः खलु। तर्हि तस्य नाम अश्वत्थाम्नः अर्थेपि द्रोणायनः इति यः प्रयोगः क्रियते सः तु प्रयोगः औपचारिकः अर्थात् लाक्षणिकः वर्तते इत्यर्थः। नाम लक्षणाशक्त्या अनादिः यः द्रोणः तस्य अपत्यं यः द्रोणायनः तद्वत् प्रकृते अपि लक्षणाशक्तिं पुरस्कृत्य द्रोणस्य अपत्यः यः वर्तते अश्वत्थामा तस्य अर्थं वक्तुम् अपि द्रोणायनः इति शब्दः लक्षणाशक्तिं पुरस्कृत्य प्रयुज्यते अथवा प्रयोक्तुं शक्यते इति तावदेव। यदि तादृशः प्रयोगः क्वापि दृष्टः स्यात् अतः एव कथयन्नस्ति।
अन्यथा द्रौणिः इति तु अस्ति एव, परन्तु द्रौणायनः लक्षणाशक्तिं पुरस्कृत्य अश्वत्थाम्नः अपत्यार्थेऽपि प्रयोक्तुं शक्यते इत्यपि अस्ति। कथयति तदिदं बाह्वादिभ्यश्चिति सूत्रे भाष्ये स्पष्टं, नाम बाह्वादिभ्यश्चिति सूत्रे भाष्यकारेण तत्र स्पष्टीकृतं वर्तते। तर्हि तेनापि ज्ञायते यत् भाष्यकारस्य पतञ्जलेः कालः महाभारतकालात् अनन्तरम् आसीत्। व्याकरणशास्त्र का इतिहास इति हिन्दीभाषया एकः ग्रन्थः पण्डितप्रवराणां युधिष्ठिरमीमांसकानां सः ग्रन्थः भवति, तैः रचितः भवति। तत्र कालनिर्धारणमपि सप्रमाणं तैः अस्माकं ऋषीणां कृतं वर्तते। अवश्यं सः ग्रन्थः व्याकरणस्य जिज्ञासुना स्वीये जीवने पठनीय एव। अस्तु इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। कस्मिन् सूत्रे? द्रोणपर्वतजीवन्तादन्यतरस्याम् इत्यस्मिन् सूत्रे। अधुना वयम् अग्रिमं सूत्रं प्रति गच्छामः। अग्रिमं सूत्रं भवति अनृष्यानन्तर्ये बिदादिभ्यो इति। सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे प्रथमं पदं वर्तते अनृषि इति। तत्पदं लुप्तपञ्चम्यन्तं वर्तते, नाम पञ्चम्याः तत्र लुक् जातः वर्तते। सुपां सुरुपूर्वसवर्णाच्छेया डाड्याया जालः। एतत् सूत्रं तत्तद् लुक् प्रसङ्गे अहं वदन् भवामि, स्मारयन् च भवामि। वैदिकस्वरप्रकरणादिषु तु विस्तरेण अस्य विषये पठिष्यते। एवं तर्हि अनृषि वस्तुतः अनृषेः इति वक्तव्यं पञ्चमी, परन्तु पञ्चम्याः लुक् तत्र जातः वर्तते। द्वितीयं पदम् आनन्तर्ये सप्तम्यन्तं, सप्तमीविभक्तेः एकवचनं भवति। तृतीयं पदं बिदादिभ्यः, पञ्चमीविभक्तेः बहुवचनं भवति। एवं खलु? अनन्तरस्य भावः आनन्तर्यं, तस्मिन् आनन्तर्ये, अपि च बिद आदौ येषां ते बिदादयः तेभ्यः बिदादिभ्यः इति पञ्चमीविभक्तेः बहुवचनान्तः प्रयोगः च भवति। समीचीनम्। अनुवर्तनम् अत्र अनुवर्तनं प्रकृते तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एते सर्वेपि अत्र अनुवर्तन्ते। तत्र बिदादिगणे ये शब्दाः पठिताः तेषां शब्दानां पाठः एकवारं कर्तव्यः, अपेक्षितः अस्ति। तदर्थं गणपाठे दृष्टिः कर्तव्या। के शब्दाः सन्ति पश्यामः। बिद, उर्व, कश्यप, कुशिक, भरद्वाज, उपमन्यु, किलात, कन्दर्प, किन्दर्भ, विश्वानर, ऋषिषेण, ऋष्टिषेण, ऋतभाग, हर्यश्व, प्रियक, आपस्तम्भ, कूचवार, शरद्वत्, शुनक। पठितमासीत् खलु गतसूत्रे? शुनक् इत्यपि अस्ति, ककारान्तोऽपि शब्दः दृश्यते। धेनु, गोपवन, शिग्रु, बिन्दु, भोगक, भाजन, शमिक, अश्वावतान, श्यामाक, श्यामक, श्यावली, श्यापर्ण, हरित, किन्दास, वह्यस्क, अर्कजूष, अर्कलश, बध्योग, विष्णु, वृद्ध, प्रतिबोध, रचित, रथीतर, रथन्तर, गविष्ठिर, निषाद, शबर, अलस, मठर, मृडाकु, सृपाकु, मृदु, पुनर्भू, पुत्र, दुहितृ, ननान्द्र, परस्त्री, परशुञ्च इति बिदादिः। अयं बिदादिगणः। समीचीनम्। अस्तु, इतः अग्रे कः अत्र विशेषः वर्तते तस्मिन् विषये वयं
तत्र अग्रिमे पाठे पठिष्यामः। अद्य तावत् अत्रैव अस्य पाठस्य उपसंहरणं क्रियते। मङ्गलं। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च तद्धितेषु अपत्याधिकारप्रकरणस्यास्य एषः 18 पाठः समाप्तिं गतः।